अथ 81तमोऽध्यायः। पूर्वाषाढ द्वितीयचरणम्। शिव उवाच। कर्णाटके वै शुभे देशे पुरं च शिवसंज्ञकम् वसन्ति तत्र बहवो वैश्याः पण्योपजीविनः। तन्मध्ये वैश्य एकः धरणीधरविश्रुतः। तस्य रूपवती भार्या सुन्दरी बहुसम्मतम्। व्यापारेण महादेवी धनं च बहुसञ्चितम्। ततो बहुदिने जाते तस्य मित्रं द्विजोऽप्यभूत्। ब्राह्मणः सोऽपि वै भ्रष्टः कष्टं भुक्त्वा दिने दिने। स्वर्णं शतफलं देवी हीरकं मौक्तिकं तथा स्थापितं ब्राह्मणद्रव्यं स्वगृहे मित्रकारणात्। ततो वृद्धे तु वै जाते वैश्यमृत्युरभूत्पुरा। पश्चात् पत्नी मृता तस्य व्रतिनी गर्ववर्जिता। वैश्यसेवाभवत् स्वर्गो दिव्यवर्षसहस्रकम्। पत्न्या सह वरारोहे भुक्त्वा स्वर्गफलं ततः। काकयोनी ततो लेभे चक्रवाकस्ततोऽभवत्। हंसयोनिस्ततो जातो मानुषत्वं ततो लभत्। पूर्वसम्बद्धतः पत्नी पुण्यात् पातिव्रतादपि। पुनर्विवाहिता देवी न पुत्रं सा व्यजीजनत्। वन्ध्या जाता तु सा नारी दुःखिता चाप्यहर्निशम्। तस्य देहे भवद्व्याधिः कफवातसमन्वितः। धनाढ्यो बहुधा कन्या जायन्ते च पुनः पुनः। अस्य निग्रहहेत्वर्थं शृणु सर्वं वराणने। यद्गृहे वित्तमर्धं हि ब्राह्मणाय समर्पयेत्। श्रीं लक्ष्म्यै नमो। मन्त्रेण दशायुतजपं ततः दशांशहवनं तद्वत् तर्पणं मार्जनं तथा। गामेकां कृष्णवर्णां वै स्वर्णशृङ्गी सवत्सकां ब्राह्मणाय ततो दद्यात् मुक्तालाङ्गूलग्रन्थिताम्। भोजनं कारयामास ब्राह्मणान् वेदपारगान्। 100 वा 200 देवी 300 वा विशेषतः। फलशतं सुवर्णस्य वेदी कृत्वा विचक्षणः। तन्मध्ये च द्विजस्यैव आकृतिं रौप्यस्य वै भवेत्। पूजयामास देवेशी मन्त्रेणैव पुनः पुनः। ब्रह्मा त्वं कपिलो विष्णुः सर्वसाक्षी जगन्मयः। ममापराधं देवेश क्षम्यतां पूर्वजन्मनः। द्रव्यं मित्रस्य भो देहि स्थापितं स्वगृहे मया। न दत्तं वै मया ज्ञानात् क्षम्यतां परमेश्वरी। मन्त्रेणानेन देवेशी पूजनं विधिपूर्वकम्। पूजयित्वा ततो देवी ब्राह्मणाय प्रदापयेत्। एवं कृत्वा वरारोहे शीघ्रं पुत्रः प्रजायते। काकवन्ध्या पुनर्देवी कन्यका जननं तथा। पुत्रं प्रसूयते देवी न च कन्या प्रसूयते। मृतवत्सा लभेत् पुत्रं चिरञ्जीविनमुत्तमम्। व्याधयः संशयं यान्ति नात्र कार्या विचारणा। इति 81तमोऽध्यायः।